जंघे में पातु मार्तंडः गुल्फौ पातु दुशागतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलम्बको आदित्य कवचं पुण्यम् अभिद्यं व्रजसन्निभम् यो धारयति पुण्यात्मा भक्तिमान् सतु मानवः सर्वरोगभयाद्विभ्यः मुच्यते नात्र संशयात् संवत्सरमुपाश्रित्वा साम्राज्यपदवीं लभेत् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णं कदम्बाकुसुमप्रभम् अशेषरोगसन्त्यक्तं सूर्यं ध्यायेत्तु मण्डले सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्माभिनेत्राय सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुसुवर्णतोयम् सुकुङ्कुमाभं सकुशं सुपुष्पम् प्रदत्तमादाय च हेमपत्रे सहस्रभानो भगवन् प्रसीद सहस्रभानो भगवन् प्रसीद हरिः ओम् ॐ सूर्यं सिन्दूरलोकनाथम् अमृतं वेदान्तसारं शिवम् ज्ञानब्रह्ममयं सुरेशम् अमलं लोकैकचित्तस्वम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिम् ब्रह्मा विष्णु शिवस्वरूप हृदयं वन्दे सदा भास्करम् भानो भास्कर मार्तण्डः चण्डरश्मि दिवाकरा आयुरारोग्य ऐश्वर्यं श्रियं विद्या च देहि मे जयतु जयतु सूर्य सप्तलोकैकदीपं किरणशक्तिमत् पापं क्लेशदुःखश्च नाशम् अरुणकिरणगम्यम् आदित्यम् आदिमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि ततो युध्य परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युध्याय समुपस्थितं दैवतश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्य भवेत्